श्री गणेशाय नमः। अथ श्री लक्ष्मी नारायण अष्टोत्तर शतनाम स्तोत्रम्। श्रीर्विष्णुः कमलाशारङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः इन्दिरा पुण्डरीकाक्ष रमा गरुडवाहनः भार्गवीशेषपर्यङ्को विशालाक्षी जनार्दनः स्वर्णाङ्गी वरदो देवी हरिरिन्दुमुखी प्रभुः सुन्दरी नरकध्वंसी लोकमाता मुरान्तकः भक्तप्रिया दानवारिः अम्बिका मधुसूदनः वैष्णवी देवकी पुत्रो रुक्मिणीकेशिमर्दनः वरलक्ष्मी जगन्नाथः कीरवाणी हलायुधः नित्या सत्यव्रतो गौरी शौरिः कान्तासुरेश्वरः नारायणी हृषीकेशः पद्महस्ता त्रिविक्रमः माधवी पद्मनाभश्च स्वर्णवर्णानिरीश्वरः सती पीताम्बरः शान्ता वनमाली क्षमानघः जयप्रदा बलिध्वंसी वसुधा पुरुषोत्तमः राज्यप्रदाखिलाधारो मायाकंसविदारणः महेश्वरी महादेवो परमा पुण्यविग्रहः रमा मुकुन्दः सुमुखी मुचुकुन्दवरप्रदः वेदविद्याब्धिजामाता सुरूपार्केन्दुलोचनः पुण्याङ्गना पुण्यपादो पावनी पुण्यकीर्तनः विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः सरस्वती स्वर्णगर्भो गायत्री गोपिका प्रियः यज्ञरूपा यज्ञभोक्ता भक्ताभीष्टप्रदा गुरुः स्तोत्रक्रिया स्तोत्रकारः सुकुमारी सवर्णकः मानिनी मन्दरधरो सावित्री जन्मवर्जितः मन्त्रगोप्त्री महेश्वासो योगिनी योगवल्लभः जयप्रदा जयकरः रक्षित्री सर्वरक्षकः अष्टोत्तरशतं नाम्नां लक्ष्म्या नारायणस्य च यः पठेत् प्रातरुत्थाय सर्वदा विजयी भवेत्। अथ श्री गजेन्द्रमोक्ष स्तोत्रम्। श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं। गजेन्द्र उवाच नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवं यः स्वात्मनीदं निजमाययार्पितं क्वचिद् विभातं क्वचित्तिरोहितं अविद्धदृक्साक्षुभयं तदीक्षते स आत्ममूलो वतु मां परात्परः कालेन पञ्चत्वमितेषु कृत्स्नसो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद् गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर् जन्तुः पुनः कोर्हति गन्तुमीरितुं यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमव्रणं वने भूतात्मभूतः सुहृदः समे गतिः न विद्यते यस्य च जन्म कर्म वा न नाम रूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे
निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे असताच्छाय युक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारणिच्छन्नचिदूष्मपाय तत्क्षोभविस्फूर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमूलयाय स्वांशेन सर्वतनुभिन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तिर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहमव्ययं करोतु मेदभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नाः तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीदे यस्य ब्रह्मादयो देवा वेदालोकाश्चराचराः नामरूपविभेदेन फ्लग्व्याचौकलया कृताः यथार्चिषोऽग्निः सवितुर्गभस्तयो निर्यान्ति संयान्त्यसकृत्स्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गाः स वै न देवासुरमर्त्यतिर्यं न स्त्री न षड्डो न पुमान् जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुया किम् अन्तर्बहिश्चावृतये भयोन्या इच्छामि काले न यस्य विप्लवस् तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वसृजं विश्वम् अविश्वं विश्ववेदसं विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहं नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणां मनवाप्यवर्त्मने नायं वेद स्वमात्मानं यच्छक्त्याहन्धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहं श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानः नैते यदोपससृपुर्निखिलात्मकत्वात् तत्राखिलामर्मयो हरिराविरासीत् तं तद्वदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजैः सह संस्तुवद्भिः छन्दोमयेन गरुडेन समुह्यमानश्चक्रायुधोऽभ्यगमदाशु यतो गजेन्द्रः शोन्तः सरस्युरुबलेन गृहीत आर्तो दृष्ट्वा गरुत्मतिहरिं ख उपात्तचक्रम् उत्क्षिप्य शाम्बुजकरं गिरमाह कृच्छ्रान् नारायणाखिलगुरो भगवन्नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्राहमाशु सरसः कृपयोज्जहार ग्राहाद्विपाटितमुखाद्धरिणा गजेन्द्रं सम्पश्यतां हरिरमो मुचदुस्त्रियाणाम् अथ श्री विष्णु शतनाम स्तोत्रम् ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुम् अनन्तमजमव्ययम्
नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाशसं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुं आनन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणं ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुं इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। अथ श्री बृहस्पति स्तोत्रम्। अस्य श्री बृहस्पति स्तोत्रस्य गृत्समदर्षिः अनुष्टुप् छन्दः बृहस्पतिर्देवता बृहस्पति प्रीत्यर्थं जपे विनियोगः। गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घ श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कोमलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदविद्यः पितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यः पापं नश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडा शान्तिर्भवेत् गुरोः। अथ श्री बृहस्पति कवचम्। अस्य श्री बृहस्पति कवच स्तोत्र मंत्रस्य ईश्वर ऋषिः अनुष्टुप् छन्दः गुरुर्देवता गम्बीजं श्री शक्तिः क्लीं कीलकं गुरुप्रीत्यर्थं जपे विनियोगः। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितं अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः जिह्वां पातु सुराचार्यो नासां मे वेदपारगः मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः कटिं पातु जगद्वन्द्य ऊरू मे पातु वाक्पतिः जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री लक्ष्मी नारायण श्री विष्णु श्री बृहस्पति देवार्पणमस्तु। अथ श्री लक्ष्मी नारायण अष्टोत्तर शतनाम
स्तोत्रम्। श्रीर्विष्णुः कमलाशारङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः इन्दिरा पुण्डरीकाक्ष रमा गरुडवाहनः भार्गवी शेषपर्यङ्को विशालाक्षी जनार्दनः स्वर्णाङ्गी वरदो देवी हरिरिन्दुमुखी प्रभुः सुन्दरी नरकध्वंसी लोकमाता मुरान्तकः भक्तप्रिया दानवारिः अम्बिका मधुसूदनः वैष्णवी देवकी पुत्रो रुक्मिणीकेशिमर्दनः वरलक्ष्मी जगन्नाथः कीरवाणी हलायुधः नित्या सत्यव्रतो गौरी शौरिः कान्तासुरेश्वरः नारायणी हृषीकेशः पद्महस्ता त्रिविक्रमः माधवी पद्मनाभश्च स्वर्णवर्णानिरीश्वरः सती पीताम्बरः शान्ता वनमाली क्षमानघः जयप्रदा बलिध्वंसी वसुधा पुरुषोत्तमः राज्यप्रदाखिलाधारो मायाकंसविदारणः महेश्वरी महादेवो परमा पुण्यविग्रहः रमा मुकुन्दः सुमुखी मुचुकुन्दवरप्रदः वेदविद्याब्धिजामाता सुरूपार्केन्दुलोचनः पुण्याङ्गना पुण्यपादो पावनी पुण्यकीर्तनः विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः सरस्वती स्वर्णगर्भो गायत्री गोपिका प्रियः यज्ञरूपा यज्ञभोक्ता भक्ताभीष्टप्रदा गुरुः स्तोत्रक्रिया स्तोत्रकारः सुकुमारी सवर्णकः मानिनी मन्दरधरो सावित्री जन्मवर्जितः मन्त्रगोप्त्री महेश्वासो योगिनी योगवल्लभः जयप्रदा जयकरः रक्षित्री सर्वरक्षकः अष्टोत्तरशतं नाम्नां लक्ष्म्या नारायणस्य च यः पठेत् प्रातरुत्थाय सर्वदा विजयी भवेत्। अथ श्री गजेन्द्रमोक्ष स्तोत्रम्। श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं। गजेन्द्र उवाच नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवं यः स्वात्मनीदं निजमाययार्पितं क्वचिद् विभातं क्वचित्तिरोहितम् अविद्धदृक्साक्षुभयं तदीक्षते स आत्ममूलो वतु मां परात्परः कालेन पञ्चत्वमितेषु कृत्स्नसु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद् गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर् जन्तुः पुनः कोर्हति गन्तुमीरितुं यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमौरणं वने भूतात्मभूतः सुहृदः समे गतिः न विद्यते यस्य च जन्म कर्म वा न नाम रूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे
पुरुषायात्ममूलाय मूलप्रकृतये नमः। सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे असताच्छाय युक्ताय सदाभासाय ते नमः। नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारणिच्छन्नचिदूष्मपाय तत्क्षोभविस्फूर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि। मादृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमूलयाय स्वांशेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते। आत्मात्मजाप्तगृहवित्तजनेषु शक्तिर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय। यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहमव्ययं करोतु मेदभ्रदयो विमोक्षणम्। एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नाः तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीदे यस्य ब्रह्मादयो देवा वेदालोकाश्चराचराः नामरूपविभेदेन फ्लग्व्याचौकलया कृताः यथार्चिषोऽग्निः सवितुर्गभस्तयो निर्यान्ति संयान्त्य सकृत्स्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गाः स वै न देवासुरमर्त्यतिर्यं न स्त्री न षड्डो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुया किम् अन्तर्बहिश्चावृतये भयोन्या इच्छामि काले न यस्य विप्लवस् तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वसृजं विश्वम् अविश्वं विश्ववेदसं विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम्। नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणां मनवाप्यवर्त्मने नायं वेद स्वमात्मानं यच्छक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम्। श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानः नैते यदोपससृपुर्निखिलात्मकत्वात् तत्राखिलामर्मयो हरिराविरासीत् तं तद्वदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजैः सह संस्तुवद्भिः छन्दोमयेन गरुडेन समुह्यमानस् चक्रायुधोऽभ्यगमदाशु यतो गजेन्द्रः शोन्तः सरस्युरुबलेन गृहीत आर्तो दृष्ट्वा गरुत्मतिहरिं ख उपात्त चक्रम् उत्क्षिप्य शाम्बुजकरं गिरमाह कृच्छ्रान् नारायणाखिलगुरो भगवन्नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्राहमाशु सरसः कृपयोज्जहार ग्राहाद्विपाटितमुखाद्धरिणा गजेन्द्रं सम्पश्यतां हरिरमो मुचदुस्त्रियाणाम्। अथ श्री विष्णु शतनाम स्तोत्रम्। ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकं अव्यक्तं शाश्वतं विष्णुम् अनन्तमजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं
यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुम् आनन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद्वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। अथ श्री बृहस्पति स्तोत्रम्। अस्य श्री बृहस्पति स्तोत्रस्य गृत्समदर्षिः अनुष्टुप् छन्दः बृहस्पतिर्देवता बृहस्पति प्रीत्यर्थं जपे विनियोगः। गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घ श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कोमलद्युतिः लोकपूज्यो लोकगुरुः नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवेद्यः पितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यः पापं नश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेत् गुरोः। अथ श्री बृहस्पति कवचम्। अस्य श्री बृहस्पति कवच स्तोत्र मंत्रस्य ईश्वर ऋषिः अनुष्टुप् छन्दः गुरुर्देवता गम्बीजं श्री शक्तिः क्रीं कीलकं गुरुप्रीत्यर्थं जपे विनियोगः। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितं अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः जिह्वां पातु सुराचार्यो नासां मे वेदपारगः मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः कटिं पातु जगद्वन्द्य ऊरू मे पातु वाक्पतिः जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री लक्ष्मी नारायण श्री विष्णु श्री बृहस्पति देवार्पणमस्तु। अथ श्री लक्ष्मी नारायण अष्टोत्तर शतनाम स्तोत्रम्। श्रीर्विष्णुः कमलाशारङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः
क्षीराब्धितनयाच्युतः इंदिरा पुंडरीकाक्ष रमा गरुडवाहनः भार्गवी शेषपर्यङ्को विशालाक्षी जनार्दनः स्वर्णांगी वरदो देवी हरिरिन्दुमुखी प्रभुः सुंदरी नरकध्वंसी लोकमाता मुरान्तकः भक्तप्रिया दानवारी अंबिका मधुसूदनः वैष्णवी देवकी पुत्रो रुक्मिणी केशिमर्दनः वरलक्ष्मी जगन्नाथः कीरवाणी हलायुधः नित्या सत्यव्रतो गौरी शौरिः कान्ता सुरेश्वरः नारायणी हृषीकेशः पद्महस्ता त्रिविक्रमः माधवी पद्मनाभश्च स्वर्णवर्णानिरीश्वरः सती पीताम्बरः शान्ता वनमाली क्षमानघः जयप्रदा बलिध्वंसी वसुधा पुरुषोत्तमः राज्यप्रदाखिलाधारो मायाकंसविदारणः महेश्वरी महादेवो परमा पुण्यविग्रहः रमा मुकुन्दः सुमुखी मुचुकुन्दवरप्रदः वेदविद्याब्धिजा माता सुरूपार्केन्दुलोचनः पुण्याङ्गना पुण्यपादो पावनी पुण्यकीर्तनः विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः सरस्वती स्वर्णगर्भो गायत्री गोपिका प्रियः यज्ञरूपा यज्ञभोक्ता भक्ताभीष्टप्रदा गुरुः स्तोत्रक्रिया स्तोत्रकारः सुकुमारी सवर्णकः मानिनी मंदरधरो सावित्री जन्मवर्जितः मंत्रगोप्त्री महेश्वासो योगिनी योगवल्लभः जयप्रदा जयकरः रक्षित्री सर्वरक्षकः अष्टोत्तरशतं नाम्नां लक्ष्म्या नारायणस्य च यः पठेत् प्रातरुत्थाय सर्वदा विजयी भवेत्। अथ श्री गजेन्द्रमोक्ष स्तोत्र। श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं। गजेन्द्र उवाच नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवं यः स्वात्मनीदं निजमाययार्पितं क्वचिद् विभातं क्वचित्तिरोहितं अविद्धदृक्षाक्षुभयं तदीक्षते स आत्ममूलो वतु मां परात्परः कालेन पञ्चत्वमितेषु कृत्स्नसु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद् गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर् जन्तुः पुनः कोर्हति गन्तुमीरितुं यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमौरणं वने भूतात्मभूतः सुहृदः समे गतिः न विद्यते यस्य च जन्म कर्म वा न नाम रूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे असताच्छाय युक्ताय
सदा भाषाय ते नमः। नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारणिच्छन्नचिदूष्मपाय तत्क्षोभविस्फूर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि। मादृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमूलयाय स्वांशेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते। आत्मात्मजाप्तगृहवित्तजनेषु शक्तिर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय। यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहमव्ययं करोतु मेदभ्रदयो विमोक्षणम्। एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नाः तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीदे यस्य ब्रह्मादयो देवा वेदालोकाश्चराचराः नामरूपविभेदेन फ्लग्व्याचौकलया कृताः यथार्चिषोऽग्निः सवितुर्गभस्तयो निर्यान्ति संयान्त्य सकृत्स्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गाः स वै न देवासुरमर्त्यतिर्यं न स्त्री न षड्डो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुया किम् अन्तर्बहिश्चावृतये भयोन्या इच्छामि काले न यस्य विप्लवस् तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वसृजं विश्वम् अविश्वं विश्ववेदसं विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम्। नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणां मनवाप्यवर्त्मने नायं वेद स्वमात्मानं यच्छक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम्। श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानः नैते यदोपससृपुर्निखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् तं तद्वदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजैः सह संस्तुवद्भिः छन्दोमयेन गरुडेन समुह्यमानस् चक्रायुधोऽभ्यगमदाशु यतो गजेन्द्रः शोन्तः सरस्युरुबलेन गृहीत आर्तो दृष्ट्वा गरुत्मतिहरिं ख उपात्त चक्रम् उत्क्षिप्य शाम्बुजकरं गिरमाह कृच्छ्रान् नारायणाखिलगुरो भगवन्नमस्ते। तं वीक्ष्य पीडितमजः सहसावतीर्य सग्राहमाशु सरसः कृपयोज्जहार ग्राहाद्विपाटितमुखाद्धरिणा गजेन्द्रं सम्पश्यतां हरिरमो मुच दुस्त्रियाणाम्। अथ श्री विष्णु शतनाम स्तोत्रम्। ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुम् अनन्तमजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं
त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुम् आनन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। अथ श्री बृहस्पति स्तोत्रम्। अस्य श्री बृहस्पति स्तोत्रस्य गृत्समदर्षिः अनुष्टुप् छन्दः बृहस्पतिर्देवता बृहस्पति प्रीत्यर्थं जपे विनियोगः। गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घ श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कोमलद्युतिः लोकपूज्यो लोकगुरुर् नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवेद्यः पितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यः पापं नश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेत् गुरोः। अथ श्री बृहस्पति कवचम्। अस्य श्री बृहस्पति कवच स्तोत्र मंत्रस्य ईश्वर ऋषिः अनुष्टुप् छन्दः गुरुर्देवता गम्बीजं श्री शक्तिः क्रीं कीलकं गुरुप्रीत्यर्थं जपे विनियोगः। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितं अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः जिह्वां पातु सुराचार्यो नासां मे वेदपारगः मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः कटिं पातु जगद्वन्द्य ऊरू मे पातु वाक्पतिः जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री लक्ष्मी नारायण श्री विष्णु श्री बृहस्पति देवार्पणमस्तु। अथ श्री लक्ष्मी नारायण अष्टोत्तर शतनाम स्तोत्रम्। श्रीर्विष्णुः कमलाशारङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः इंदिरा पुण्डरीकाक्ष रमा गरुडवाहनः भार्गवी शेषपर्यङ्को विशालाक्षी जनार्दनः
स्वर्णांगी वरदो देवी हरिरिन्दुमुखी प्रभुः सुंदरी नरकध्वंसी लोकमाता मुरान्तकः भक्तप्रिया दानवारी अंबिका मधुसूदनः वैष्णवी देवकी पुत्रो रुक्मिणी केशिमर्दनः वरलक्ष्मी जगन्नाथ कीरवाणी हलायुधः नित्या सत्यव्रतो गौरी शौरिः कान्ता सुरेश्वरः नारायणी हृषीकेशः पद्महस्ता त्रिविक्रमः माधवी पद्मनाभश्च स्वर्णवर्णानिरीश्वरः सती पीताम्बरः शान्ता वनमाली क्षमानघः जयप्रदा बलिध्वंसी वसुधा पुरुषोत्तमः राज्यप्रदाखिलाधारो मायाकंसविदारणः महेश्वरी महादेवो परमा पुण्यविग्रहः रमा मुकुन्दः सुमुखी मुचुकुन्दवरप्रदः वेदविद्याब्धिजा माता सुरूपार्केन्दुलोचनः पुण्याङ्गना पुण्यपादो पावनी पुण्यकीर्तनः विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः सरस्वती स्वर्णगर्भो गायत्री गोपिका प्रियः यज्ञरूपा यज्ञभोक्ता भक्ताभीष्टप्रदा गुरुः स्तोत्रक्रिया स्तोत्रकारः सुकुमारी सवर्णकः मानिनी मंदरधरो सावित्री जन्मवर्जितः मंत्रगोत्री महेश्वासो योगिनी योगवल्लभः जयप्रदा जयकरः रक्षित्री सर्वरक्षकः अष्टोत्तरशतं नाम्नां लक्ष्म्या नारायणस्य च यः पठेत् प्रातरुत्थाय सर्वदा विजयी भवेत्। अथ श्री गजेन्द्रमोक्ष स्तोत्र। श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं। गजेन्द्र उवाच नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवं यः स्वात्मनीदं निजमाययार्पितं क्वचिद् विभातं क्वचित्तिरोहितं अविद्धदृक्साक्षुभयं तदीक्षते स आत्ममूलो वतु मां परात्परः कालेन पञ्चत्वमितेषु कृत्स्नसु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद् गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर् जन्तुः पुनः कोर्हति गन्तुमीरितुं यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमौरणं वने भूतात्मभूतः सुहृदः समे गतिः न विद्यते यस्य च जन्म कर्म वा न नाम रूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे असताच्छाय युक्ताय सदाभासाय ते नमः। नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय
नमोपवर्गाय परायणाय गुणारणिच्छन्नचिदूष्मपाय तत्क्षोभविस्फूर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमूलयाय स्वांशेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तिर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहमव्ययं करोतु मेदभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नाः तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीदे यस्य ब्रह्मादयो देवा वेदालोकाश्चराचराः नामरूपविभेदेन फ्लग्व्याचौकलया कृताः यथार्चिषोऽग्निः सवितुर्गभस्तयो निर्यान्ति संयान्त्य सकृत्स्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गाः स वै न देवासुरमर्त्यतिर्यं न स्त्री न षड्डो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुया किम् अन्तर्बहिश्चावृतये भयोन्या इच्छामि काले न यस्य विप्लवस् तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वसृजं विश्वम् अविश्वं विश्ववेदसं विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहं नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणां मनवाप्यवर्त्मने नायं वेद स्वमात्मानं यच्छक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहं। श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानः नैते यदोपससृपुर्निखिलात्मकत्वात् तत्राखिलामर्मयो हरिराविरासीत् तं तद्वदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजैः सह संस्तुवद्भिः छन्दोमयेन गरुडेन समुह्यमानस् चक्रायुधोऽभ्यगमदाशु यतो गजेन्द्रः शोन्तः सरस्युरुबलेन गृहीत आर्तो दृष्ट्वा गरुत्मतिहरिं ख उपात्त चक्रम् उत्क्षिप्य शाम्बुजकरं गिरमाह कृच्छ्रान् नारायणाखिलगुरो भगवन्नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्राहमाशु सरसः कृपयोज्जहार ग्राहाद्विपाटितमुखाद्धरिणा गजेन्द्रं सम्पश्यतां हरिरमो मुचदुस्त्रियाणाम्। अथ श्री विष्णु शतनाम स्तोत्रम्। ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकं अव्यक्तं शाश्वतं विष्णुम् अनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं
श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुम् आनन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद्वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। अथ श्री बृहस्पति स्तोत्रम्। अस्य श्री बृहस्पति स्तोत्रस्य गृत्समदर्षिः अनुष्टुप् छन्दः बृहस्पतिर्देवता बृहस्पति प्रीत्यर्थं जपे विनियोगः। गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घ श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कोमलद्युतिः लोकपूज्यो लोकगुरुर् नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदविद्यः पितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यः पापं नश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेत् गुरोः। अथ श्री बृहस्पति कवचम्। अस्य श्री बृहस्पति कवच स्तोत्र मंत्रस्य ईश्वर ऋषिः अनुष्टुप् छन्दः गुरुर्देवता गम्बीजं श्री शक्तिः क्रीं कीलकं गुरुप्रीत्यर्थं जपे विनियोगः। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितं अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः जिह्वां पातु सुराचार्यो नासां मे वेदपारगः मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः कटिं पातु जगद्वन्द्य ऊरू मे पातु वाक्पतिः जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री लक्ष्मी नारायण श्री विष्णु श्री बृहस्पति देवार्पणमस्तु। अथ श्री लक्ष्मी नारायण अष्टोत्तर शतनाम स्तोत्रम्। श्रीर्विष्णुः कमलाशारङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः इंदिरा पुण्डरीकाक्ष रमा गरुडवाहनः भार्गवी शेषपर्यङ्को विशालाक्षी जनार्दनः स्वर्णांगी वरदो देवी हरिरिन्दुमुखी प्रभुः सुन्दरी नरकध्वंसी
लोकमाता मुरान्तकः भक्तप्रिया दानवारिः अम्बिका मधुसूदनः वैष्णवी देवकी पुत्रो रुक्मिणीकेशिमर्दनः वरलक्ष्मी जगन्नाथः कीरवाणी हलायुधः नित्या सत्यव्रतो गौरी शौरिः कान्ता सुरेश्वरः नारायणी हृषीकेशः पद्महस्ता त्रिविक्रमः माधवी पद्मनाभश्च स्वर्णवर्णानिरीश्वरः सती पीताम्बरः शान्ता वनमाली क्षमानघः जयप्रदा बलिध्वंसी वसुधा पुरुषोत्तमः राज्यप्रदाखिलाधारो मायाकंसविदारणः महेश्वरी महादेवो परमा पुण्यविग्रहः रमा मुकुन्दः सुमुखी मुचुकुन्दवरप्रदः वेदविद्याब्धिजा माता सुरूपार्केन्दुलोचनः पुण्याङ्गना पुण्यपादो पावनी पुण्यकीर्तनः विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः सरस्वती स्वर्णगर्भो गायत्री गोपिका प्रियः यज्ञरूपा यज्ञभोक्ता भक्ताभीष्टप्रदा गुरुः स्तोत्रक्रिया स्तोत्रकारः सुकुमारी सवर्णकः मानिनी मन्दरधरो सावित्री जन्मवर्जितः मन्त्रगोत्री महेश्वासो योगिनी योगवल्लभः जयप्रदा जयकरः रक्षित्री सर्वरक्षकः अष्टोत्तरशतं नाम्नां लक्ष्म्या नारायणस्य च यः पठेत् प्रातरुत्थाय सर्वदा विजयी भवेत्। अथ श्री गजेन्द्रमोक्ष स्तोत्रम्। श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं। गजेन्द्र उवाच नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवं यः स्वात्मनीदं निजमाययार्पितं क्वचिद् विभातं क्वचित्तिरोहितं अविद्धदृक्षाक्षुभयं तदीक्षते स आत्ममूलो वतु मां परात्परः कालेन पञ्चत्वमितेषु कृत्स्नसु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद् गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर् जन्तुः पुनः कोर्हति गन्तुमीरितुं यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमौरणं वने भूतात्मभूतः सुहृदः समे गतिः न विद्यते यस्य च जन्म कर्म वा न नाम रूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे असताच्छाय युक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारणिच्छन्नचिदूष्मपाय तत्क्षोभविस्फूर्जितमानसाय
नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमूलयाय स्वांशेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तिर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहमव्ययं करोतु मेदभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नाः तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीदे यस्य ब्रह्मादयो देवा वेदालोकाश्चराचराः नामरूपविभेदेन फ्लग्व्याचौकलया कृताः यथार्चिषोऽग्निः सवितुर्गभस्तयो निर्यान्ति संयान्त्य सकृत्स्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गाः स वै न देवासुरमर्त्यतिर्यं न स्त्री न षड्डो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुया किम् अन्तर्बहिश्चावृतये भयोन्या इच्छामि काले न यस्य विप्लवस् तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वसृजं विश्वम् अविश्वं विश्ववेदसं विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणां मनवाप्यवर्त्मने नायं वेद स्वमात्मानं यच्छक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानः नैते यदोपससृपुर्निखिलात्मकत्वात् तत्राखिलामर्मयो हरिराविरासीत् तं तद्वदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजैः सह संस्तुवद्भिः छन्दोमयेन गरुडेन समुह्यमानस् चक्रायुधोऽभ्यगमदाशु यतो गजेन्द्रः शोन्तः सरस्युरुबलेन गृहीत आर्तो दृष्ट्वा गरुत्मतिहरिं ख उपात्त चक्रम् उत्क्षिप्य शाम्बुजकरं गिरमाह कृच्छ्रान् नारायणाखिलगुरो भगवन्नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्राहमाशु सरसः कृपयोज्जहार ग्राहाद्विपाटितमुखाद्धरिणा गजेन्द्रं सम्पश्यतां हरिरमो मुचदुस्त्रियाणाम् अथ श्री विष्णु शतनाम स्तोत्रम् ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुम् अनन्तमजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं
वरेण्यं वरदं विष्णुम् आनन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। अथ श्री बृहस्पति स्तोत्रम्। अस्य श्री बृहस्पति स्तोत्रस्य गृत्समदर्षिः अनुष्टुप् छन्दः बृहस्पतिर्देवता बृहस्पति प्रीत्यर्थं जपे विनियोगः। गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घ श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कोमलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवेद्यः पितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यः पापं नश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेत् गुरोः। अथ श्री बृहस्पति कवचम्। अस्य श्री बृहस्पति कवच स्तोत्र मंत्रस्य ईश्वर ऋषिः अनुष्टुप् छन्दः गुरुर्देवता गम्बीजं श्री शक्तिः क्रीं कीलकं गुरुप्रीत्यर्थं जपे विनियोगः। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितं अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः जिह्वां पातु सुराचार्यो नासां मे वेदपारगः मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः कटिं पातु जगद्वन्द्य ऊरू मे पातु वाक्पतिः जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री लक्ष्मी नारायण श्री विष्णु श्री बृहस्पति देवार्पणमस्तु।